हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमा तु ज्ञायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोश्चेहा भवत्पुनः ततो भिक्वं व्यक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञं तन्वानान् अवध्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमा तु ज्ञायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोश्चेहा भवत्पुनः ततो भिक्वं व्यक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञा सर्वहुतः संभृतं प्रखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाव्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञं तन्वानान् अवध्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः स
सचन्त यत्र पूर्वे साध्याः सन्ति देवा हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात्ता स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमा तो ज्ञायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोश्चेह भवत्पुनः ततो विख्वं व्यक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवायज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवायज्ञं तन्वानान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात्ता स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्येषानो यदन्येनातिरोहति एतावानस्य महिमा तो ज्ञायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोश्चेह भवत्पुनः ततो विख्वं व्यक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचोभयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवायज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवायज्ञं तन्वानान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा
हरिः ॐ सहस्रशिरेखा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वस्येषानो जदन्येनातिरोहति एतावानस्य महिमा तु ज्ञायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व उदयत्पुरुषः पादोश्चेह भवत्पुनः ततो भिक्वं व्यक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रान्द्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुंसिष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं ग्रीष्मैध्वः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाजदज्ञं तन्वानान् अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा